त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकहै बिल्वपत्रं च अच्छिद्रै कोमलै शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं कोटिकन्या महादानं तिलपर्वसकोटयः काञ्चनं श्रीलदानेन एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं हौस्यामि देवेस्य एकबिल्वं शिवार्पणं रामलिङ्गप्रतिष्ठा च वैवाहिकं कृतं तथा कानि च सन्दानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेशा नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणां तथाकं दशकूपयोः यज्ञकोटिसहस्रश्च एकबिल्वं शिवार्पणं दंशिकोटिसहस्रेषु अश्वत्थातक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणं बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपतनयं तदा अनेक जन्म पापानि एकबिल्वं शिवार्पणं बिल्वाष्टकनिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह एकबिल्वं शिवार्पणम् अंते।